बैद्यनाथ श्री मंदिर से जुड़े सभी भक्तों का हार्दिक अभिनंदन। आज दिनांक 11 अगस्त दिन मंगलवार श्रावण मास शिवरात्रि को बाबा बैद्यनाथ मंदिर पे ज्योतिर्लिंग पे जो है चढ़ावा का पूजन किया जाएगा। मास कृष्ण पक्ष शिवरात्रि तिथि को दिन मंगलवार। सर्वासाधके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयवस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। मालिके नमानयति कसन सततः सुभद्रिकां काम्बीलवासिनीं मा ॐ मा श्री सते लक्ष्मी सपन्या बहोरात्रे पार्श्वे न च दाढिरूपमश्विनो व्यातं मा ईशान्यखानान् मुम्मयि खान सर्वलोकं मयि खान। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयवस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। ॐ काली काली महाकाली कालिके पापनाशिनी सर्वस्यारति हरे देवी नारायणी नमोस्तुते। ॐ भगवती जय दुर्गायै नमः। ॐ भगवती जय दुर्गायै नमः। बाबा बैद्यनाथ जय मैया पार्वती भगवती जय दुर्गायै नमः। अवीरम गुलालम समर्पयामि जय भगवती दुर्गायै नमः। ओम अक्षतां समर्पयामि ओम भगवती जय दुर्गायै नमः। मृतोर्मुक्षीयमामृतात् सुगंधित द्रव्यम समर्पयामि। माल्यचादरी वे प्रभु मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां मां पुष्माल्यां समर्पयामि ओम भगवती जय दुर्गायै नमः। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियाजुधं त्रिजन्म पापसंहारं बिल्वपत्रं तवार्पणम्। सर्वनाथ और माता पार्वती का जो है वो संपन्न हुआ, वहीं से कल्याण हो। हर हर महादेव ओम नमः शिवाय। वहीं से आशीर्वाद ग्रहण करेंगे। ओम दीर्घायु सौ खदे खरिद्वा जस्वे चत्वा खड़ाम्य अधोध्वम दीर्घायुर्भूत्वा सतबलसा विलोहता तो मंत्रार्थ शपला साधे। कल्याण हो आप सभी भक्तों का, सभी यजमानों की मनोकामना पूर्ण करे। श्री मंदिर से जुड़े जितने भी भक्त हैं, हर हर महादेव।